ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ गोत्रिण्यै नमः ॐ शिवायै नमः ॐ क्तार्यै नमः ॐ महासेनाय नमः ॐ आग्नाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वाक्तार्यै नमः ॐ महासेनायै नमः ॐ आग्नाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ र्तार्यै नमः ॐ महासेनायै नमः ॐ आग्नाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ श शिवाय नमः ॐ वाक्ताल्यै नमः ॐ महासेनाय नमः ॐ आग्नाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्तार्यै नमः ॐ महासेनाय नमः ॐ आग्नाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्तार्यै नमः ॐ महासेनायै नमः ॐ आग्नाचक्रेश्वर्य नमः ॐ नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ तार्यै नमः ॐ महासेनाय नमः ॐ आग्नाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ओम समय संकेताये नमः ओम वाराह्ये नमः ओम पौत्रिण्ये नमः ओम शिवाये नमः ओम वाक्ताल्ये नमः ओम महासेनाये नमः ओम आज्ञाचक्रेश्वर्ये नमः ओम अरिग्ने नमः पञ्चम्यै नमः ॐ दण्डनाथायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्तार्यै नमः सेनाय नमः ॐ आग्नाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ ाह्यै नमः ॐ गौत्रिण्यै नमः ॐ शिवायै नमः ॐ वाक्तार्यै नमः ॐ महासेनाय नमः ॐ आग्नाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वाक्तार्यै नमः सेनाय नमः ॐ आग्नाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः